नवरात्री विशेष मध्ये श्रवण दुर्गाष्टक स्तोत्र। कात्यायनी महामाये धारिणी चंडी दुर्गा दुर्गादेवी नमोस्तुते सुते काली वासुदेवसहोदरी वसुन्धराश्रिये नन्दे दुर्गादेवी नमस्तुते योगनिद्रे योग योगमाये महेश्वरी योगसिद्धिकरी शुद्धे दुर्गा देवी नमोस्तुते दुर्गादेवी नमोस्तु ते शङ्खचक्रगदापाणे शर्गजायत बाहुवे धरे धन्ये दुर्गा देवी नमोस्तुते ऋग्यजुस्सामथर्वाणश्चतुस्सामन्तलोकिने ब्रह्मस्वरूपिणी ब्राह्मी दुर्गादेवी नमोस्तु ते वृष्णीनां कुलसम्भुते सहोदरी वृष्णिरूपधरे धन्ये दुर्गादेवी नमोस्तु ते सर्वज्ञे सर्वज्ञे सर्वे सर्वे शे सर्वसाक्षिणी सर्वामृतजटाभारे दुर्गादेवी नमोस्तु ते महासत्वे अष्टमी नवमी प्रिये प्रिये भद्रे दुर्गादेवी नमोस्तु ते दुर्गाष्टकमिदं पुण्यं भक्तितो यः पठेन्नरः सर्वकामम् अवाप्नोति दुर्गालोकं स गच्छति